कालो दाताहं विश्वतो मुखः सर्वहरश्चामभवत्सभविष्यता कीर्तिसिद्धिर्वाक्षनारेण सुतरेर्माधुरीक्षमा योतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं मुष्टीनां वासुदिशिनां मौनं चैवास्मि गुण्यानां ज्ञानज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यच्चात्मया भुजन विष्टम्याहृतं कृत्स्नं एकांशेन स्थितो जगत्तो हरिः ओम् ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता एकादशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मनोनिग्रहाय परमं गुह्यमध्यात्मसञ्चितं यत्त्वयोक्तं महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनं अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्याङ्गस्वतोमुखं विविसूर्यसहस्रस्य भवेद्युपपत्युत्या यदि भासद्रुते साक्षात् भावस्तस्य तत्तावितया विष्णो भद्रायो मोदनञ्जयः प्रणम्य शिरसादेवं कृताञ्जलिपालिका Murali cable medum incoming.